तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यां एताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्चाया चूरणशबलं चन्द्रशकलं धनुःशौणासीरं किमिति न निबध्नाति दिशनां दुनोतुध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सगजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमतनवाटी विटपिनाम् तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विषामृत्यैः पन्ती कृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्या तलिकलभसश्रीभिरलकैः परितं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ती स्मरदहनचक्षुर्मधुलिहः।